नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः चतुष्पञ्चविंशतितमः श्लोकः अहमत्र पठामि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधि किं प्रभाषेत किमासीद व्रजेद किम्। अथ श्लोकस्य पदच्छेदः। स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधिः किं प्रभाषते किम् आसीद व्रजेद किम्। अथ श्लोकस्य अस्य अन्वयः। अर्जुनः उवाच हे केशव समाधिस्थस्य स्थितप्रज्ञस्य भाषा का स्थितधीः किं प्रभाषते किमासीद किं व्रजेद। अनन्तरं श्लोकस्य अस्य सारांशः भवन्तः शृण्वन्तु। श्लोकेऽस्मिन् अर्जुनः भगवन्तं कृष्णं प्रति समाधिं ज्ञानं च प्राप्तस्य नरस्य लक्षणं किमिति पृच्छति। भो कृष्ण, समाधौ स्थितस्य निश्चलज्ञानयुक्तस्य सिद्धपुरुषस्य लक्षणं किं भवति। स्थितप्रज्ञावान् सः कथं भाषते वर्तते प्रवर्तते। अस्य श्लोकस्य सारांशः एषः एव। धन्यवादः।